ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये शान्तयेत् अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। अनल्पदग्धारिपुरानलोज्ज्वलैः अनल्पदद्घारिपु दग्धारि अनल् अनल्पदद्घारिपुरानलो दग्धारि ओ दग्धारि अनल्पदग्धारिपुरानलो लोज्ज्वलैः अनल्पदग्धा रिपुरानलोच रानलोज्ज्वलैः निजप्रतापैर्वलयम् ज्वलद्भुवः निजप्रतापैर्वलयं ज्वलद्भुवः निजप्रतापैर्वलयं ज्वलद्भुवः प्रदक्षिणी प्रदक्षिणीकृत्य जयाय सृष्टया पदक्षिणी पदक्षिणीकृत्य जयाय सृष्टया पदक्षिणीकृत्य जयाय सृष्टया रराजनीराजनया स राजघः रराजनीराजनया स राजघः रराजनीराजनया स राजघः अ, अनल्पदग्धा दग्धा रिपुरान रिपुरा रानलोच लोज्ज्वलैः మొత్తం ఒకే పదం ఆ, నిజప్రతాపైః వలయం ज्वलद्भुवः प्रदक् प्रदक्षिणीकृत्य आ, जयया सृष्टया रराज नीराजनया सः राजघः ఇక్కడ క్రియాపదం రరాజ ఆ, सः राजघः रराज आम्, कथं सः किं कृत्वा प्रदक्षिणीकृत्य आम्, किं किं प्रदर्शिनीकृत्य वलयं प्रदर्शिनीकृत्य आ, राजघः आ, रराज किं आ, कस्याः वलयम् याः वलयं जलद्भुवः वलयं भुवः वलयम् भुवः वलयम् ज्वलत् ज्वलत् अस्ति वलयम् भुवः वलयम् यत् ज्वलत् भुवः वलयं यत् ज्वलत् अस्तु तत् प्रदक्षिणीकृत्य नीराजनया कया नीराजनया नीराजनया हम्म। अत्र सृष्टया नीराजनया इति कस्मै भवति वा सृष्टया जयया जयाय सृष्टया सृष्टया जयाय सृष्टया जयाय नीराजनया सृष्टया नीराजनया नीराजनया प्रराज कैः ज्वलत् निजप्रतापैः अनल्पदग्धा दग्धा रिपुरानलो ज्वलैः हम्म, निजप्रतापैः हम्म, आ, అంతే కాబట్టి रराज రాజఘः సహ అనల్పదగ్ధారిపురానలోజ్వలైः నిజప్రదాపైः ज्वलत् भुवः वलयम् प्रदक्षिणीकृत्य जयाय सृष्टया
नीराजनया रराज। सः राजघः अनल्पदग्धा दग्धारिपुरानलोज्ज्वलैः निजप्रतापैः ज्वलत् आ, भुवः वलयम् हम्म। आ, जयाय सृष्टया नीराजनया प्रदक्षिणीकृत्य रराज। ज्वलत् भुवः वलयं प्रदक्षिणीकृत्य। ज्वलत् भुवः वलयं प्रदक्षिणीकृत्य आ, जयाय सृष्टया नीराजनया रराज। हम्म। आ, अत्र भेदः कः किम् अस्ति इत्युक्ते अर्थभेदः कः? किमिति? आ, ज्वलत् आ, इति पूर्वं किम् किमर्थं वक्तव्यमिति वा? आमां ज्वलत् भुवः वलयं हम्म। ज्वलत् वलयं भुवः तत्र भेदः कः? नाम ज्वलत् इत्यस्य निजप्रतापैः इत्यनेन सम्बन्धः अस्ति, अतः निजप्रतापैः ज्वलत् इति आदौ वक्तव्यम्। किं तत् ज्वलदस्ति इत्युक्तौ वलयमस्ति। कस्याः वलयं? भुवः वलयम्। अतः ज्वलत् भुवः वलयम् इति उच्यते चेत् तत् समीचीनं ज्ञायते। अस्तु। हम्म? एवं राजघः। राजघः नाम राज्ञः हन्ति इति राजघः। नाम राज्ञः हन्ति नाम शत्रून् हन्ति इति अर्थः। हम्म। नाम शत्रुघाती अथवा शत्रुघ्नः इत्यपि वक्तुं शक्यते। नाम शत्रुनाशकः सः अनलः अनल्पदग्ध अरिपुर अनलोज्ज्वलैः। नाम किम् अनल्पं दग्धानि। अनल्पं नाम किम्? अल्पं न नाम महत् इत्यभिप्रायः। बहूनि अरिपुराणि नाम शत्रूणां राज्यानि राष्ट्राणि दग्धानि। केन? अनलवत् उज्ज्वलैः। केन दग्धानि वस्तुगत्या इत्युक्तौ तेन तस्य प्रतापेन दग्धानि इत्यभिप्रायः। निजप्रतापः सः कथमस्ति इत्युक्तौ आ, बहूनां शत्रुराज्यानां किं दाहे नाम नाशने यत् अनलम् अस्ति। अनलः नाम कः? अग्निः। हम्म। अग्निः इव उज्ज्वलमस्ति, बहु प्रकाशमानं दीप्यमानमस्ति तस्य निजप्रतापः। निजप्रतापः नाम स्वीयप्रतापः। अत्र प्रतापः इत्यनेन किमभिप्रेतम् इत्युक्तौ न केवलं शौर्यम् परन्तु तत् शौर्यं केन उत्पन्नम् इत्युक्तौ कोशदण्डाभ्यां तदुत्पन्नम् इति उच्यते। नाम राज्यं किं कीदृशं भवति इत्युक्तौ राज्ये सप्ताङ्गम् इति किञ्चित् भवति। नाम राज्यं नाम किम् इत्युक्तौ राज्ञः कार्यं राज्यं। राज्ञा यत् कर्तव्यं तद् राज्यं। तत् किम् इत्युक्तौ स्टेट् इति इदानीम् उच्यते। तत् हम्म। सप्ताङ्गं भवति। नाम सप्त अङ्गानि तत्र भवन्ति। प्रथमः राजा, अनन्तरम् अमात्यः, अनन्तरं कोशः, अनन्तरं तत्र राष्ट्रम् इति तत्र कोशः, एवं दुर्गं बलं नाम सैन्यं सुहृत् इत्येवं रूपेण भवति तत्। हा? तर्हि अ, तत्र अ, अ, मुख्यं यत् बलमस्ति नाम यत् बलं नाम यत् सैन्यमस्ति तस्य किं पालनार्थं नाम टु मेंटेन् सैन्यस्य नाम संस्थापनार्थं पालनार्थं च धनमपेक्षते। धनं कस्मात् आगच्छति? कोशात् आगच्छति। कोशः अपि एकं सप्ताङ्गं, सप्ताङ्गे अन्तर्भूतम् एकम्। कोशः इत्युक्ते ट्रेजरी इति वा? ट्रेजरी। ट्रेजरी। हा। तर्हि एवं खलु यावत् नाम सम्यक् ट्रेजरी भवति तावत् सम्यक् डिफेन्स् कृते इन्वेस्ट् कर्तुं शक्यते, उपयोक्तुं शक्यते तद्धनम्। इत्यतः कोशेण बलस्य नाम सैन्यस्य इदं भवति। तर्हि अत्र प्रतापः इत्यनेन इदं कोशदत्तम् इत्यभिप्रायः। नाम कोशबलात् यत् सैन्यं तस्य बहु सम्यगासीत् तद्बलात् सः अरिपुराणां दाहं करोति नाम अरिपुरान् जयति इत्यभिप्रायः। हम्म। हम्म।
तर्हि एतादृशैः निजप्रतापैः कोशदण्डसमुत्थितैः प्रतापैः ज्वलत् दीप्यमानमस्ति भुवः वलयं किं भूमण्डलम् इति। तादृशं भूमण्डलं, वलयं नाम मण्डलं, तर्हि भूमण्डलं सर्वमपि प्रदक्षिणीकृत्य, नाम किमस्ति, परिभ्रम्य, नाम इदानीं सः राजा विजिगीषुर्भवेत् इति उच्यते। नाम अ, किं राज्यानाम् अन्येषां सर्वेषामपि छत्राधिपत्यं तस्य भवेत् इति उच्यते। तर्हि तेन किं क्रियते, आदौ स्वराज्यात् अन्येषां राज्यानां कृते जयार्थं सः गच्छति, पुनः प्रत्यागच्छति खलु। आम्। तर्हि किं भवति, एकं सर्किल् भवति। तर्हि तदेव प्रदक्षिणं, प्रदक्षिणीकृत्य, तर्हि तस्य जयाय सृष्टया, नाम इदानीं सः जितः, सर्वदिग्जेता सः अभवत्। सर्वदिक्षु यानि राज्यानि सन्ति तेषां राज्यानां जेता अभवत् सः। सर्वाणि राज्यानि जित्वा सः पुनः स्वपुरम् आगतः। तर्हि सः प्रदक्षिणीकृत्य आगतः, तदा तस्य जयाय सृष्टया, नाम यदा सः जितः तदर्थं सृष्टा, नाम किम्, किं तत्र सृष्टा इत्यस्य अरेञ्ज्ड् इत्यर्थः प्रकृते। हम्म। किं किं सृष्टं, सृष्टया नीराजनया, नीराजनं नाम किम्, आरतिः, आम्। आरती ज्ञायते खलु। आम्। तया सह शुशुभे, नाम यदा राजा शत्रून् जित्वा स्वराज्यम् आगच्छति तदा पुरोहितैः नीराजनया तस्य स्वागतं कर्तव्यम् इति प्रसिद्धिः, क्रियते इति प्रसिद्धिः। इदमस्माकमपि देशेषु भवति खलु। इदानीं सम्यक् कार्यं कृत्वा गृहम् आगच्छन्ति चेत् तत्र आदौ नीराजनं दत्वा गृहे किं गृहे किं प्रवेशयन्ति। అంటే దిష్టి తీయడం దిష్టి లాంటిదే తీయటం లేకపోతే? లాంటిదే, అదే మామూలుగా హారతి తీస్తారు, హారతి తీసి ఇంటికి లోపలికి రమ్మంటారు। ఇది మన అవునవును. ఆ. ఇదాनीं प्रायः विवाह सन्दर्भेषु एव दृश्यते एतादृशम्। आम् आम्। सन्दर्भेषु यदा प्रथमवारं पत्नीं स्वीकृत्य सः पतिः गृहं यदि प्रति आगच्छति, तदा तत्र सिंहद्वारे एव तस्य नीराजनं कृत्वा अन्तः आनयन्ति। इदं नाम भिन्नभिन्नसन्दर्भेषु क्रियते। तत्र विजययात्रां परिसमाप्य यदा राजा पुनः स्वपुरम् आयाति तदापि कर्तव्यं क्रियते इति प्रसिद्धिः। तर्हि एवं रूपेण सः भूमण्डलं सर्वं जित्वा सः यदा स्वपुरम् आयाति तदा तस्य नीराजनया तस्य सम्यक् तस्य शोभनं, नाम तस्य शोभा ज्ञायते इति, तया शोभया सः राजते इति उच्यते। हम्म। तया नीराजनाय। रराज इत्युक्ते राजते इति। हम्म। लिटिल् राजते। लिटि राजदीप्तौ। हम्म। अत्र अनल्पदग्धारिपु अनल्पदग्धारि दग्ध पुर अरिपुर अनलोज्ज्वलैः। अनलोज्ज्वलैः। प्रथमम् एतत् दग्धरिपुः इति प्रथमम् उच्यते वा? इत्युक्ते अनल्पम् इति पदम् न अल्पम् एतस्य अनल्पम्, विशेषणम्। अनल्पम् इति क्रियाविशेषणम्। आम्। अनल्पं दग्धानि अनल्पदग्धानि। ओ अस्तु। आ, अनल्पानि दग्धानि इति भवति वा? अनल्पं दग्धानि, अनल्पं यथा स्यात् तथा दग्धानि। हम्म। अनल्पं दग्धानि अनल्पदग्धानि। अरीणां पुराणि अरिपुराणि। अरीणां पुराणि अरिपुराणि। आ, अन्, अनल् आ, अनल्पदग्धानि च तानि अरिपुराणानि। हम्म। अनिपुराणि। आ, हम्म। अनल्पदग्धारिपुराणि। अह, अनल्पदग्धानि अरिपुराणि यैः सः अनल्पदग्धा अरिपुरः अनलः। आ। अह, अथवा उज्ज्वलाः इति, नाम प्रकृते
इत्युक्ते अनलेन उज्ज्वलः नो चेत् अनलः एव उज्ज्वलः न न न तथा नागच्छति वा? अनल्पदग्धा अरिपुराः कः प्रतापः प्रतापेन दग्धानि हम्म। हम्म तर्हि अनल्पदग्धानि अरिपुराणि यैः प्रतापैः ते अनल्पदग्धा अरिपुराः ते कथं सन्ति अनलवद् उज्ज्वलाः अनलवत् तापः उज्ज्वलः। अनल किम् अनल्पदग्धा अरिपुराः नाम अरिपुरविशिष्टः यः प्रतापः सः अनलवत् उज्ज्वलः अस्ति तर्हि अनल्पदग्धा अरिपुराः अनलवद् उज्ज्वलाः अनल्पदग्धा अनलोज्ज्वलाः इति आगच्छति अनलवत् उज्ज्वलाः। आ, प्रथममस्ति अनल्पं दग्धानि अनल्पदग्धानि। अरीणां पुराणि अरिपुराणि। हम्म आ, अनल्पदग्धानि आ, च तानि अरिपुराणि अरिपुरा हा अनल्पदग्धानि अरिपुराणि यैः बहुव्रीहि यैः यैः अनल्पदग्धारिपुराणि अनल्पदग्धारिपुराः यतः अनल्पदग्धारिपुराः हम्म, ते आ, अनलवदुज्ज्वलाः अनलोज्ज्वलाः ते अनलवत् उज्ज्वलाः अनलोज्ज्वलाः इदानीं अनल्पदग् कर्मधारयः अनलवदुज्ज्वलाः अनलोज्ज्वलाः अनल्पदग्धारिपुराश्च ते अनलोज्ज्वलाः अनल्पदग्धारिपुरा अनलोज्ज्वलाः अनल्पदग्धाश्च अनल्पदग्धा रिपुराश्च ते हम्म आ, अनलोज्ज्वलाः अनल्पदग्धा रिपुरानलोज्ज्वलाः। हम्म आ, निजस्य इत्युक्ते निजः इत्युक्ते तस्य इति स्वस्य स्वस्य। इत्यभिप्रायः आ, निजस्य प्रतापः। हम्म निजस्य प्रतापः निजप्रतापः। तावत् तावत् अन्यत् किमपि नास्ति। नास्ति एकवारं श्लोकं पठतु अनल्पदग्धारिपुरानलोज्ज्वलैः निजप्रतापैर्वलयं ज्वलद्भुवः प्रदक्षिणीकृत्य जयाय सृष्टया रराजनीराजनया स राजघः।